श्रीमान् नारायणीयम् दशकम् ९५ आदोहये रन्यगर्भीम तनुमा विकलजीवात्मिकामः स्थितस्त्वम् जीवत्वम् प्राप्यमः या वर्तसे वर्तते विश्वयोने तत्र दुर्बुद्धे न सत्वे न तु बुद्धयुगलम् भक्तिभावम् गते न चित्वा सत्वनचित्वा पुनरनुपहितो वर्तिता एतवमेव। सत्त्वोन्मेषात् कदाचित् खलु शयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि रोद्धते देविवारा चित्तम् तावद्गुणाश्च ग्रथितमिहमिधस्तानि सर्वाणि रोद्धुम् तुल्ये त्वय्येकभक्तिः शरणमिति भवान् हंस रुपिण्यगादीत् सन्ति श्रेयांसि भूयांस्यतिरुचिभिदया र्मिणाम् निर्मितानि क्षुद्रानन्दाश्च सान्ता ता बहुविधयगतः कृष्णतेभ्यो भवेयुः त्वम् चाचख्याधसख्ये ननुमहिततमाम् श्रेयसाम् भक्तिमेकाम् त्वद्भक्त्या नन्दतुल्यः खलु विषयदुषाम् सम्मदः केन वा स्यात् त्वद्भक्त्या तुष्टबुद्धे सुखमिहचरतु विच्युता शस्यचाशाः सर्वास्युः सौख्यमय्यः सलिलकुवरगस्येव तोयैकमय्यः तो सोऽयम् खलिन्द्रलोकम् कमलजभवनम् योगसिद्धिश्च हुद्याः नाकांशत्येतदास्ताम् स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः त्वद्भक्तो बाध्यमानो विचविषयलसायविन्द्रिया शान्तिहेतोः भक्त्यैवाम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्तार्चिद्दीपितार्चिद्दहति किल यथा भूरि दारुप्रपञ्चम् त्वद्भक्त्योघे तथैव दा, प्रदहति दुरितम् दुर्मदः चित्ताद्रीभावमुच्चैर्वपुषि च पुलकम् हर्षबाष्पम् च हित्वा चित्तम् शुद्ध्येत्कथम् वा किमुवहुतपसा विद्यया वीतभक्तेः त्वद्गाथा मृज्यमानो यमात्मा चक्षुर्वत्तसूक्ष्मम् भजति न तु तथाभ्यस्तया तर्ककोट्या ध्यानम् ते शीलयेयम् समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्षः पूरकाद्यैर्जितपवनपथश्चित्त पद्मम् त्वाञ्चम् ऊर्ध्वाग्रम् भावयित्वा रविविधृषिखिनः सम्विचिन्त्योपरिष्टात् तत्रस्थम् भावये त्वाम् स जलदजलधरश्यामलम् कोमलाङ्गम् आनीलस्लक्ष्मकेशम् జ్వలితమకరత్కుండలం మందహాస సందాద్రం కౌస్తుభ్రీ పరిగత వనమాలోరువారాభిరామం శ్రీవత్సంగుబాహు మృదుర సదురచేల చారుస్ధోరుమంభోరుల పదం భావేం సర్వాంగేష్ంగరంగుతుకమితి ముహుర్ధారయేషిత్తం तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनम् तु चेत्तः परम् वितन्वन् अन्यन्नो चिन्तयेयम् मुहुरिति समुपारूढयोगो भवेयम् इत्थम् त्वध्यानयोगे सति कुनरणिमाद्यष्टसंसिद्धयः दूरश्रुत्यादयोऽपि ह्यहमकमिकया सम्पतेर्युर्मुरारे वत्सम्प्राप्तौ विलम्बावहमखिलमिदम् नाद्रिये कामयेऽहम् त्वामेवानन्दपूर्णम् पवनपुरपते पाहि माम् सर्वतापात् श्रीहरये नमः